करे स्त्री नयना सर्वांग भूषाभूता नीला समद्दिमाशपाशदशकां शलिका यामस्तत्तपिते हरो कमलज अन्तं मधुकैटभा अर्धशक्त्यै नमः कुङ्कुममक्षदान् पुष्पं समर्पयामि अर्धशक्त्यै नमः हाथमालय वंदन करिए सर्वशक्तियै नमः नमस्करोमि और स्व भगवते नमो नमः पुष्पं समर्पयामि तुलसीपत्रम् ओम नमो भगवते नमः ओम विष्णवे नमः ओम वसद्गराय नमः ओम हृत्प्रभवे नमः ओम हृद्गतये नमः ओम भूतात्मने नमः ओम भावाय नमः ओम परमात्मने नमः ओम अभ्याय नमः ओम मुक्त्यगतये नमः ओम पुरुषाय नमः ओम साक्षिण्ये नमः ओम शत्रुघ्नाय नमः प्रधानपुरुषेश्वराय नमः नाशिवपुषे नमः श्रीमते नमः केशवाय नमः पुरुषोत्तमाय नमः सर्वाय नमः शिवाय नमः स्थानवे नमः भूताय नमः जय नमः धातुरुत्तमाय नमः अप्रमेयाय नमः ऋषिकेशाय नमः पद्मनाभाय नमः अमप्रभवे नमः विश्वकर्मणे नमः मनवे नमः सृष्टे नमः सविष्ठाय नमः अग्रजाय नमः शाश्वस्थानाय नमः कृष्णाय नमः मंगलाय नमः ईशानाय नमः प्राणदाय नमः प्राणाय नमः नष्टाय नमः नष्टाय नमः प्रजापतये नमः हिरण्यगर्भाय नमः भूगर्भाय नमः माधवाय नमः मधुसूदनाय नमः ईश्वराय नमः विक्रम्ये नमः धनिन्ये नमः मेधाविन्ये नमः विक्रमाय नमः अनन्तमाय नमः दुरादष्टाय नमः कृतघ्नाय नमः आत्मवताय नमः सुरेशनाय नमः धर्मणाय नमः विश्वरेदशे नमः प्रजाभवाय लोकाक्षरे नमः सुरादक्षाय नमः धर्मदक्षाय नमः प्रजापतये नमः चतुरात्मने नमः चतुर्व्यूहाय नमः चतुर्दष्टाय नमः चतुर्भुजाय नमः राजिन्ये नमः भोजनाय नमः भक्तये नमः शाहिन्यवे नमः शिखरादिजाय नमः अनगाय नमः विजयाय नमः जत्रे नमः विश्वयोने नमः ભગવાન સત્યનારાયણ ભગવાનની પૂજા અને ભગવાનની કથા કરવા માટે આજના દિવસે આપણે બેઠા છીએ ધનતેરસનો દિવસ આજનો શુભ અને પવિત્ર સારું આરોગ્ય આપણું રે આજના દિવસે પૂજા કરવાથી એટલા માટે પૂજા કરવાની પછી નું ધન ભગવાન સત્યનારાયણ ભગવાનની પૂજા અને ભગવાનની કથા કરવા માટે આજના દિવસે આપણે બેઠા છીએ ધનતેરસનો દિવસ આજનો શુભ અને પવિત્ર સારું આરોગ્ય આપણું રે આજના દિવસે પૂજા કરવાથી એટલા માટે પૂજા કરવાની પછી નું ધન સ્વ ભગવતે નમો નમઃ पुष्पं समर्पयामि तुलसीपत्रम् ओम स्वाहाय स्वाहा एक बार पानी मूको स्वाहाय स्वाहा ત્રણ વાર પાણી મૂકી આપો
ની જય શ્રી સત્યનારાયણ દેવ